ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य परिभाषाप्रकरणे भवामः। प्रकरणस्यास्य तत्र षष्ठः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे तत्र अस्माभिः षष्ठीस्थाने योगः इति सूत्रमादाय विचारः कृतः। षष्ठीस्थाने योगः इति सूत्रं यद्यपि वयं पठन्तः स्मः, तस्य सूत्रस्य आदौ अस्माभिः सामान्येन तत्र अर्थविवेचनं कृत्वा तस्य उदाहरणं दृष्टं। दध्यत्र इत्यादौ इको यणचि इत्यनेन सूत्रेण यण विधानं क्रियते। तत्र च सूत्रम् इकः यण अचि, तत्र इकः इत्यत्र या षष्ठी तस्याः षष्ठ्याः कः अर्थः इति अस्माभिः तत्र ज्ञातं यत् इक् इत्यस्य स्थाने आगत्य तत्र यण तिष्ठति, यण इति आदेशः भवति इति। तत्र नाम एतादृशः अर्थः कुतः क्रियते? यद्यपि शास्त्रानुरोधेन क्रियते तत् सत्यं, शास्त्रानुरोधः कः? शब्दानुशासनं कर्तव्यम् इति। तथापि तत्र लोके ये षष्ठ्यर्थाः व्यवह्रियमाणाः सन्ति तान् षष्ठ्यर्थान् स्वीकृत्य तु वयम् अत्र समन्वयनं कर्तुं न शक्नुमः। तत्र च अस्माभिः व्याख्यायां दृष्टं, तत्र भाष्ये उक्ताः शताधिकाः अथवा शतं षष्ठ्यर्थाः ये वर्तन्ते, ये च आर्थाः, यौनाः, मौखाः, स्रौवाः इत्यादिरूपेण भवन्ति, लोके व्यवह्रियन्ते। तेषु यस्य कस्यापि षष्ठ्यर्थस्य निर्धारणम् इकः यण अचि इत्यादौ कर्तुं न शक्यते शास्त्रे क्वचित्। अतः तत्र तादृशी सा षष्ठी अनिर्धारितसम्बन्धविशेषा षष्ठी भवति। तत्र अस्माभिः उदाहरणाय नाम तदेव जन्यजनकभावादिसम्बन्धमादायापि तत्र परिशीलनं कृतं। नाम सामान्येन षष्ठ्याः ये अर्थाः श्रूयन्ते ते अर्थाः किम् अत्रापि सम्भवेयुः वा इति, परन्तु न सम्भवन्ति इति कृत्वा एव तत्र शास्त्रीयः नाम व्याकरणशास्त्रगतः कश्चन नियमविशेषः प्रकल्प्यते। यद्यपि लोके कदाचित् एवं स्थाने योगः इति सर्वथा नाम अयम् अर्थः तत्र स्वीक्रियेत इति न वक्तुं शक्नुमः वयं, परन्तु शास्त्रे तु विशेषेण एषः नियमः सूत्रकारेण क्रियते। स्थाने योगः इत्यस्य शब्दस्य विग्रहः अपि अस्माभिः दृष्टः, अग्रे अपि वक्ष्यते। यद्यपि पूर्वमुक्तमेव स्थानेन योगः यस्याः इति विग्रहः कृतः, तत्र निपातनादेव सप्तम्याः अलुक् भवति इत्यादि सर्वेपि विचाराः अस्माभिः विचारिताः। वयं व्याख्यायां भवामः। तत्र च अस्माभिः व्याख्यायाम् अन्तिमा पङ्क्तिः पठिता आसीत्। लोके तावत् 100 षष्ठ्यर्थाः आर्थाः, यौनाः, मौखाः, स्रौवाश्च इत्यादिरूपेण। ततः अग्रे अस्माभिः पठनीयं वर्तते। किं कथयति व्याख्याता? शब्दस्य शब्देन त्रयः एव सम्बन्धाः इति।
बुद्धिः क्व स्थापनीया अनिर्धारितसम्बन्धविशेषा या षष्ठी सा स्थाने योगा भवति इति। इतः पूर्वमेतावता किमुक्तं वर्तते? नाम लोके 100 अर्थाः षष्ठ्याः भवन्ति, आर्थाः यौनाः इत्यादयः। समीचीनं। तत्र शब्दस्य शब्देन त्रयः एव सम्बन्धाः भवन्ति। नाम कस्यचित् एकस्य शब्दस्य केनचन अपरेण शब्देन सह त्रयः सम्बन्धाः तत्र भवन्ति। उच्यते आनन्तर्यं सामीप्यं प्रसङ्गश्चेति इति। आनन्तर्यम् इति एकः सम्बन्धः भवति, सामीप्यम् इति सम्बन्धान्तरं भवति, प्रसङ्गः च इति तृतीयः कश्चन सम्बन्धः तत्र भवति। एवं खलु। अग्रे कथयति तत्र निर्धारणार्थम् इदं सूत्रम् इति भाष्यम् इति। आनन्तर्यं न अन्तरम् अनन्तरं, नाम यत्र अनन्तरं व्यवधानं न भवति किमपि, तादृशव्यवधानस्य अभावः आनन्तर्यम् इत्युच्यते। अतः आनन्तर्यगतसम्बन्धाः भवन्ति केषाञ्चन शब्दानां कैश्चित् शब्दैः सह। एवमेव सामीप्यम् इति तु विषयः स्पष्टः एव। नाम शब्दस्य शब्देन सह सामीप्यगतसम्बन्धः भवति। एवमेव प्रसङ्गः इति। नाम प्रसङ्गवशात् केषाञ्चन शब्दानां कैश्चित् शब्दैः सह सम्बन्धः उपस्थाप्यते। तत्र अग्रे कथयति तत्र अन्यतमार्थनिर्धारणम् इदं सूत्रम् इति भाष्यं। नाम एते ये त्रयः सम्बन्धाः पूर्वं मुख्यतया उच्यमानाः वर्तन्ते, के आनन्तर्यं सामीप्यं प्रसङ्गश्च इति। तर्हि तत्र अन्यतमार्थं नाम तत्र अन्यस्य कस्यचित् अर्थविशेषस्य निर्धारणार्थम् इदं सूत्रं भवति इति। नाम एते सामान्याः ये अर्थाः सन्ति, आनन्तर्यादयः अर्थाः, ते तु शब्दगताः सम्बन्धाः सन्ति एव, परन्तु अत्र तु इतः कश्चन भिन्नः अन्यः कश्चन सम्बन्धः अत्र यः वर्तते तस्य निर्धारणार्थम् इदं सूत्रं षष्ठी स्थाने योगा इति सूत्रं पठ्यते इत्यर्थः। तद् अग्रे इतोपि विषयं स्पष्टीकुर्वन् वदिष्यति। आनन्तर्यं सामीप्यं प्रसङ्गः अथवा प्रकृते अन्यतमार्थनिर्धारणं कीदृशं किं तद् इति अनुपदमेव अग्रिमेन विवरणेन स्पष्टीभविष्यति। किं कथयति ततश्च इको यणचि इत्यादौ इकः इति षष्ठ्या स्थानम् उच्यते इति। नाम अत्र षष्ठी या वर्तते तया षष्ठ्या स्थानमुच्यते। इदानीम् इकः इत्यत्र षष्ठी का अस्ति वस्तुतः इति चेत् तत्र प्रकृतिः का अस्ति, प्रत्ययः कः अस्ति? इक् इति प्रकृतिः वर्तते। अपि च ततः विहिता विभक्तिः वर्तते ङस्। सुवौजस् अम् औड् षष्ठाभ्यां भिस् इत्यादि श्रूयते किल अस्माभिः। ङस् इति उच्यते। तर्हि तत्र उच्यमानं वर्तते नाम इको यणचि इत्यादौ इकः इति षष्ठ्या, नाम इकः इत्यत्र या षष्ठी श्रूयते, इक् इति प्रकृतेः, ङस् इति या षष्ठी श्रूयते, तस्याः तया षष्ठ्या स्थानम् उच्यते। नाम तस्याः षष्ठ्याः अर्थः स्थानम् इति, अथवा तस्य सा षष्ठी स्थाने योगा इति उक्तमेव खलु। स्थानम् उच्यते नाम स्थानस्य निर्देशः क्रियते इत्यर्थः। तस्मिन् प्रकृत्यर्थे इक् निरूपकतया अन्वेति इति। नाम स्थानम् इति अस्ति खलु, स्थानम् इत्यस्य यः प्रकृत्यर्थः वर्तते, स्थानम् इत्यत्र प्रकृतिः का? स्थान इति। प्रत्ययः कः? अम् इति।
तर्हि तस्मिन् प्रकृत्यर्थे नाम स्थानम् इत्यस्य प्रकृत्यर्थे इक् नाम यया षष्ठ्या स्थानम् उच्यते तस्याः षष्ठ्याः या प्रकृतिः सा का प्रकृतिः इक् सः इक् निरूपकतया अन्वेति इति नाम स्थानम् इत्यस्य इक् इति निरूपकं भवति इति स्थानं किं तर्हि नाम कस्य स्थाने इति आकाङ्क्षायाम् इकः स्थाने इति भावः अत्र वाक्यस्य कथनस्य। ततः कथयति अचिपरतः इकः प्रसङ्गे यण् स्यादिति नाम अचिपरतः इति अर्थः कथं लभ्यते इति तु तस्मिन् इति निर्दिष्टे इति परिभाषापठनसमये स्फुटीभविष्यति विषयः। तस्मिन् किम् उक्तम् अचिपरतः इकः प्रसङ्गे नाम तत्र त्रयः सम्बन्धः शब्दस्य उक्तः खलु उपरि आनन्तर्यं सामीप्यं प्रसङ्गश्च इति तत्र स्थानं च प्रसङ्गः इति अग्रे वक्ष्यते। अतः सः प्रसङ्गः अत्र ग्राह्यः नाम सः अन्यतमः अर्थः अत्र प्रसङ्गत्वेन गृहीतः इति विषयः अत्र अवगन्तव्यः। तर्हि किं कथयति अचिपरतः इकः प्रसङ्गे यण् स्यात् इति स्थानञ्च प्रसङ्गः इति वक्ष्यते अग्रे सः विषयः इतोपि स्पष्टीभविष्यति। समीचीनं नाम एतया पङ्क्त्या भवन्तः इदमेव अवगच्छन्तु अचिपरतः इकः स्थाने यण् भवति इत्यर्थः। समीचीनं विवरणवाक्ये त्वस्मिन् नाम अचिपरतः इकः प्रसङ्गे यण् स्यात् इति यद् विवरणवाक्यम् अस्ति कस्य विवरणवाक्यम् अस्ति एतद् विवरणवाक्यं नाम सूत्रार्थः कस्य वर्तते इति चेत् इदं विवरणवाक्यम् इको यणचि इत्यस्य वर्तते इति। तर्हि विवरणवाक्ये त्वस्मिन् इकः इति षष्ठी नाम इकः इत्यत्र षष्ठी अस्ति खलु ङस् इति सा षष्ठी निरूपकतायाम् इति नाम सा षष्ठी निरूपकतायाम् अस्ति इति पुनरुक्तिः न शङ्क्या इति। इकः इत्यत्र विद्यमाना या षष्ठी उक्तं खलु नाम इदं यद् विवरणवाक्यम् उक्तं किं विवरणवाक्यम् अचिपरतः इकः प्रसङ्गे यण् स्यात् इति यद् विवरणवाक्यम् उक्तम् अस्मिन् वाक्ये इकः इति षष्ठी नाम इकः इत्यत्र या षष्ठी अस्ति सा षष्ठी निरूपकतायां वर्तते नाम एषा षष्ठी निरूपिका वर्तते अथवा निरूपकतायाम् अस्याः अन्वयः अस्ति। एवं कृत्वा अत्र पुनरुक्तिदोषः न शङ्क्यः। कुतः पुनरुक्तिदोषः जायते इति चेत् पूर्वं किम् उक्तं पश्यन्तु इको यणचि इत्यादौ इति षष्ठ्या स्थानम् उच्यते ततः परं किम् उक्तं तस्मिन् प्रकृत्यर्थः इक् निरूपकतया अन्वेति नाम इक् अपि निरूपकतया अन्वेति। अधुना विवरणवाक्ये भवन्तः एवं बोधं कुर्वन्तः सन्ति यत् इकः इत्यत्र या षष्ठी वर्तते सा तस्याः अपि निरूपकता वर्तते नाम निरूपकतायां तस्याः अपि अन्वयः भवति इति चेत् प्रकृतिः अपि निरूपिका वर्तते प्रत्ययः षष्ठीविभक्तिः अपि तत्र निरूपिका अस्ति इति कृत्वा पुनरुक्तिः अत्र जायते। प्रकृत्या एव तत्र निरूपकत्वम् उच्येत अथवा षष्ठ्या एव तत्र तत्र निरूपकत्वं षष्ठ्याः एव तत्र निरूपकत्वं स्यात् उभयोः कस्यचन एकस्यैव निरूपकत्वं स्यात्। अतः एतादृशी पुनरुक्तिः तु अत्र व्याख्यासमये न शङ्क्या। कुतः न शङ्क्या अग्रे कथयति यथा देवदत्तस्य अवयवः पाणिरिति इति नाम देवदत्तस्य अवयवः पाणिः वस्तुतः पाणेः अन्तर्भावः देवदत्ते एव भवति एवं खलु नाम पाणिं सम्मेल्य देवदत्तः भवति खलु देवदत्तः अस्ति इति कृत्वा पाणिः अपि देवदत्तत्वेन व्यवह्रियते। एवमेव यथा देवदत्तस्य अवयवस्य पाणौ
तत्र देवदत्तः अस्ति, देवदत्तस्य पाणिः अपि देवदत्तः अस्ति इति एतादृशी पुनरुक्तिः न शङ्क्यते। तद्वद् अत्रापि इकया भवति प्रकृतिः, सा प्रकृतिः अपि निरूपिका वर्तते। षष्ठी या वर्तते सा षष्ठी अपि स्थानस्य निर्देशिका काचित् निरूपिका एव अस्ति इति कृत्वा अत्र पुनरुक्तिदोषः न शङ्क्यः इति कश्चन विचारः अत्र उपस्थापितः। एतत् श्रुत्वा यदि भवन्तः पुनः पुनः एतं विचारं पठन्ति बोधः स्यात्। यदि सद्यः अयं विचारः नापि अवगम्यते तर्हि एतावत्पर्यन्तम् इदं तु अवगन्तव्यं यत् अत्र षष्ठी या वर्तते तस्याः षष्ठ्याः अर्थः कः इति। स च अर्थः अयमेव, नाम एषा षष्ठी स्थाने योगा वर्तते। आहत्य तत्र इदमेव अत्र प्रतिपादयितुम् इष्टं वर्तते, नान्यत् किमपि। अस्तु, अग्रे आगच्छामः। अग्रे कश्चन विचारः अस्ति। कथयति ऊदुपधाया गोहः इत्यत्र तु गोहः इति षष्ठी न स्थानार्थिका। उपधापदसमभिव्याहारेण अवयवषष्ठीत्वनिर्धारणात् परिभाषाणाञ्च अनियमे नियमार्थमेव प्रवृत्तेः इति एषा पङ्क्तिः अस्माभिः अवगन्तव्या वर्तते। अस्याः पङ्क्तेः आरम्भात् पूर्वम् अहं भवतां सविधे एकं विषयम् एतत् पङ्क्तिसम्बद्धं वक्तुम् इच्छामि। सः कः विषयः इति चेत् तत्र सर्वत्रापि अस्मिन् शास्त्रे या षष्ठी श्रूयमाणा वर्तते सा षष्ठी स्थाने योगा, समग्रापि सा षष्ठी स्थाने योगा षष्ठी एव अस्ति इति नास्ति। अवधानेन श्रोतव्यं। क्वचित् नाम स्थाने योगा षष्ठी क्व अवगन्तव्या इति चेत् यस्याः क्वचिदपि सम्बन्धविशेषः अस्माकं निर्धारणकोटौ नान्तर्भवति। वयं तस्याः षष्ठ्याः सम्बन्धम् अथवा तस्याः षष्ठ्याः ये 100 आर्थाः यौनाः मौखाः इत्यादयः ये 100 अर्थाः उक्ताः, तेषु यदि तस्याः षष्ठ्याः न क्वापि अन्तर्भावः भवति, सङ्गतिरेव न जायते, तत्रैव षष्ठी स्थाने योगा इति परिभाषया सा षष्ठी स्थाने योगा षष्ठी अस्माभिः ज्ञातव्या। समीचीनम्। यत्र तु एते अर्थाः बुद्धिमानाः वर्तन्ते सूत्रेषु, के अर्थाः? आर्थाः, यौनाः, मौखाः, स्रौवाः वा, नाम सम्बन्धादयः अर्थाः, जन्यजनकभावादि अर्थाः ये अस्माभिः गतपाठे अपि चर्चिताः, ते सम्बन्धाः यत्र बुद्धिमानाः वर्तन्ते, अस्माभिः साक्षात् ज्ञायन्ते। अहम् अत्र इदानीम् अवयवावयविभावसम्बन्धः वर्तते, अतः अत्र षष्ठी वक्तव्या, नाम अस्याः षष्ठ्याः अर्थः स्फुटः जायते। तादृशेषु स्थानेषु सा षष्ठी, यस्याः षष्ठेः बोधः तत्र जायमानः वर्तते, नाम निर्धारणं किञ्चन जायमानं वर्तते सम्बन्धादिवशात्, तर्हि तत्र षष्ठीस्थाने योगा इत्यस्याः परिभाषायाः अपेक्षा नास्ति। एषा परिभाषा तु तत्रैव तिष्ठति यत्र उच्चारितायाः षष्ठ्याः इको यणचि इत्यादौ उच्चारिताया षष्ठिः इकः इति इत्यादिषष्ठ्याः यत्र सर्वथा सम्बन्धनिर्धारणमेव न जायते, नाम अर्थनिर्धारणमेव न जायते इत्यादि।
अतः तादृशम् एकम् उदाहरणम् अत्र अस्माकं पुरतः यच्छन्नस्ति कः ग्रन्थकारः, यत्र षष्ठीस्थाने योग इत्यस्य प्रवृत्तिः न भवति। कुतः? यतः तत्र षष्ठी या श्रूयमाणा वर्तते तस्याः अर्थः स्पष्टतया ज्ञायते, तस्याः अर्थस्य सम्बन्धाद्यर्थस्य स्पष्टतया निर्धारणं कर्तुं शक्यते। तदर्थं कथयति। किं कथयति इति पश्यन्तु। ऊदुपधाया गोहः, इदानीम् अस्माभिः ऊदुपधायाः गोहः इत्यस्य सूत्रस्य अर्थः एकम् उदाहरणं च द्रष्टव्यं स्यात्। ततः परम् अत्रत्या या पङ्क्तिः वर्तते अथवा यः विचारः अस्माभिः क्रियमाणः वर्तते, नाम षष्ठी एषा विभक्तिः सर्वत्रापि शास्त्रे यत्र यत्र श्रूयमाणा वर्तते तत्र सर्वत्रापि षष्ठीस्थाने योग इत्यस्याः परिभाषायाः उपस्थितिः न भवति भोः इति। समीचीनम्। ओम्। तर्हि ऊदुपधाया गोहः इति सूत्रं वयं सामान्येन द्रक्ष्यामः, एकं तस्य उदाहरणम् अपि पश्यामः। तत्र ऊदुपधायाः गोहः अस्य पदच्छेदः कथम्? ऊत् उपधायाः गोहः। तत्र ऊत् इति प्रथमाविभक्तेः एकवचनं भवति। समीचीनम्। उपधायाः इति उपधा इति शब्दस्य षष्ठीविभक्तेः एकवचनं भवति, उपधायाः इति। ततः गोहः, गोहः इति गोः इति हकारान्तस्य षष्ठीविभक्तेः एकवचनं भवति। समीचीनम्। आम्। एतत् सूत्रं प्रति गतसूत्रात् अचि इति अनुवर्तते। ततश्च अन्यस्य कस्य अनुवर्तनं भवति चेत् अङ्गस्य, अङ्गाधिकारे इदं पठितम्। अस्तु, इदानीं सूत्रार्थं पश्यन्तु एकवारं। गोहः अङ्गस्य उपधायाः ऊकारादेशः भवति अजादौ प्रत्यये परतः इति। समीचीनं। तर्हि तत्र एकम् उदाहरणं साधयामः, ततः विषयः स्पष्टः भवति। निगूहति इति उदाहरणं साधयामः। तत्र नि उपसर्गपूर्वकः गुः संवर्णे इति धातुः भवति। कः धातुः भवति? गुः संवर्णे। वस्तुतः सूत्रे गुः संवर्णे इति धातोः एव निर्देशः गोहः एवं रीत्या कृतः वर्तते। नाम तस्य गुणं विधाय, गुह धातोः गुणं नाम उकारस्य ओ इति गुणं विधाय निर्देशः कृतः वर्तते। वस्तुतः यः धातुः वर्तते सः धातुः कियान् अस्ति? गुह एतावान्नेव अस्ति। हकारान्तः, ह इति व्यञ्जनान्तः एषः धातुः गुह, एवं खलु? तत्र तस्य गुणपूर्वकं निर्देशः कृतः अस्ति अत्र गोहः एवं रीत्या। सूत्रे भवन्तः गोहः इत्यनेन किम् अवगच्छन्तु? गुह इत्यस्य षष्ठीविभक्तेः एकवचनं, नाम धातुः यः अस्ति तस्य धातोः निर्देशार्थं सूत्रे गोहः इति प्रयुक्तं वर्तते। अतः गोहः इति षष्ठ्यन्तम् अस्ति इति भवन्तः मनसि स्थापयन्तु। समीचीनम्। तर्हि धातुः वर्तते गुह। वस्तुतः गुः इति भवति, गुः संवर्णे, परन्तु गुः इति सः ऊदितधातुः वर्तते। ऊत् इति यस्य सः ऊदित, नाम हू इत्यत्र हकारोत्तरवर्ती ऊकारः यः वर्तते तस्य इत् संज्ञा भवति, लोपः भवति। तस्य ऊदितकरणस्य तु फलं वयम्
अग्रे द्रक्ष्यामः। समीचीनं। तर्हि गुह नि उपसर्गपूर्वकः गुहधातुः। ततः अत्र तिप् प्रत्ययः भवति, मध्ये विकरणम् आगच्छति, स्थितिः जायते, नि गुह अ ति, नि गुह अ ति। इदानीं नि गुह अ ति इत्यवस्थायां गुह इत्यत्र ह्रस्वः उकारः अस्ति। समीचीनं। रूपं तु अस्माभिः किं साधनीयं? निगूहति इति। ह्रस्वः उकारः अस्ति, तस्य ह्रस्वस्य उकारस्य दीर्घः ऊकारः येन क्रियते तत् सूत्रम् इदम् अस्ति। किम्? ऊदुपधायागोहः नाम गोहः उपधायाः ऊत् स्यात् इति। गोहः नाम गुहधातुः, तस्य गोहः इति षष्ठी अस्ति तत्र। गुः इति धातोः इति अर्थः कस्य? गोहः इत्यस्य। उपधायाः नाम उपधावर्णः यः वर्तते, गुह इत्यत्र उपधावर्णः कः वर्तते इति चेत् गकारोत्तरवर्ती उकारः, तस्य ऊत् भवति नाम दीर्घः ऊकारः भवति इत्यर्थः। अतः निगूह अति, निगूहति इति रूपं सिद्धं भवति। समीचीनम्। अस्तु, इति तु रूपसिद्धिः दृष्टा। किमर्थम् एषा रूपसिद्धिः अस्माभिः दृष्टा? अस्माकं सैद्धान्तिकः विचारः यः प्रवर्तमानः वर्तते तस्य अवगमनाय अस्माभिः एषा रूपसिद्धिः दृष्टा। अत्र वयं कं सिद्धान्तं वदन्तः स्मः? अत्र वयं चर्चयन्तः स्मः यत् तत्र ऊदुपधाया गोहः इति सूत्रे या षष्ठी श्रूयते तत्र षष्ठीस्थाने योगः इति परिभाषा न उपतिष्ठते। समीचीनं। कुतः? यतः तत्र षष्ठ्याः कश्चन अर्थः यः वर्तते सः स्पष्टतया अवगम्यमानः वर्तते। कः अर्थः वर्तते इति एतदर्थं पुनः व्याख्यायाः पङ्क्तिं प्रति आगच्छन्तु, पश्यन्तु। ऊदुपधायाः गोहः इत्यत्र तु गोहः इति षष्ठी न स्थानार्थिका, नाम गोहः इत्यत्र गोहः स्थाने ऊत् भवतु इति अर्थः तत्र नावगन्तव्यः। कुतः? उपधापदसमभिव्याहारेण, नाम तत्र किञ्चन इतोपि यत् षष्ठ्यन्तं पदं पठितं वर्तते उपधायाः, तस्य उपधा इति पदस्य समभिव्याहारेण, समभिव्याहारः नाम तस्य तत्र सङ्गत्या अथवा तत्र साकं यत् पठितं वर्तते, नाम तत्र गोहः इत्यनेन सह यत् पदं पठितं वर्तते ऊदुपधायाः इति, एवं खलु? नाम तस्य समभिव्याहारेण, समभिव्याहारं नाम साहित्यम् अथवा समभिव्याहारः नाम सहितः इति वा अर्थः। अतः तस्य समभिव्याहारेण नाम साहित्येन, नाम तेन सह एव तत्र पठितः वर्तते उपधा इति पदम् ऊदुपधायाः इति कृत्वा, तेन किं कथयति? समभिव्याहारेण अवयवषष्ठीत्वनिर्धारणात्, नाम अत्र अवयवषष्ठीत्वं निर्धार्यते, अवगम्यते। नाम गुह इति यः धातुः वर्तते तस्य धातोः यः उपधावर्णः अथवा तस्य धातोः या उपधा तस्याः ऊत् भवतु इत्यर्थः। समीचीनम्। अतः अत्र अवयवी कः वर्तते इति चेत् गुह इति धातुः अवयवी वर्तते। तस्य अवयविनः अवयवः कः वर्तते इति चेत् उपधावर्णः वर्तते। उपधावर्णः कः वर्तते? उ वर्तते। अलः अन्त्यात् पूर्व उपधा इति अग्रे पठिष्यते अस्माभिः। गुह इत्यत्र अन्त्यः अल् वर्तते ह इति, तस्य च
उपधावर्णः भवति उ इति। सः उ इति उपधावर्णः अथवा उ इति उपधा कस्य अवयवः भवति इति चेत् गुह इति अवयविनः अवयवः भवति। यथा तत्र देवदत्तस्य पाणिः अथवा देवदत्तस्य हस्तः इतिवत्, अथवा वृक्षस्य शाखा इतिवत्। समीचीनम्। अतः तत्र उच्यते अवयवषष्ठीत्वनिर्धारणात्, नाम गोहः उपधा एवं रीत्या अवयवावयविभावसम्बन्धे उपस्थिते अत्र या षष्ठी वर्तते सा षष्ठी तस्याः षष्ठ्याः अर्थः स्फुटतया ज्ञायमानः वर्तते। नाम अत्र कश्चन अवयवावयविभावाख्यः सम्बन्धः वर्तते, अतः तस्मिन् सम्बन्धे अत्र षष्ठीविभक्तिः अस्ति, षष्ठी शेषे इत्यनेन। समीचीनम्। अतः तत्र षष्ठीस्थाने योगा इत्यनेन प्रवृत्तिः कर्तुं न शक्यते। तेन गुह इत्यस्य धातोः स्थाने ऊत् भवतु इति अर्थः वक्तुं न शक्यते। कुतः? यतः पदान्तरसमभिव्याहारबलात् तच्च उपधा इति पदात्, इति पदस्य साहित्येन, सहितस्य भावः साहित्यं, साहित्यं नाम तद् समभिव्याहारः इति। अतः तत् समभिव्याहारेण तत्र अवयवावयवित्वसम्बन्धः स्फुटः एव, स्पष्टतया एव ज्ञायमानः वर्तते। अतः समीचीनम्। आम्, तर्हि गोहः इत्यत्र तु षष्ठीस्थाने योग इत्यस्य प्रवृत्तिः भवितुं न अर्हति। परन्तु उपधायाः अपरापि षष्ठी वर्तते खलु तत्र। उपधायाः इत्यत्र तु षष्ठीविभक्तिः या वर्तते सा अनिर्धारितसम्बन्धविशेषा एव अस्ति। अतः उपधायाः स्थाने, तत्र तु स्थाने इति आगमिष्यत्येव, तत्र नास्ति संशयः। एवं वा न वा? तत्र तु स्थाने इत्यस्य आगमनं भविष्यत्येव, नाम उपधायाः स्थाने ऊकारादेशः भवति इति। यतः उपधावर्णः यः अस्ति ऊ, तम् अपाकृत्य एव खलु ऊ तस्य स्थाने भविष्यति। अतः तत्र उकारस्य प्रसङ्गे ऊ भवति। अतः उपधायाः इत्यत्र तु या षष्ठी सा षष्ठी अनिर्धारितसम्बन्धविशेषा एव। परन्तु तत्र गोहः इत्यत्र तु साक्षात् उपधा इति उच्चारिते सति उपधया गुह इत्यस्य अवयविनः अवयवावयविभावसम्बन्धः वर्तते इति कृत्वा तत्र एषा षष्ठी न भवति। अतः एव उक्तवान् ऊदुबधायाः गोहः इत्यत्र गोहः इति षष्ठी न स्थानार्थिका, केवल गोहः इत्यस्य कृते एव उक्तवान्। उपधायाः इत्यत्र तु स्थानार्थिका एव षष्ठी वर्तते। स्थानार्थिका नाम स्थाने योगा षष्ठी एषा वर्तते इत्यर्थः। अग्रे कथयति, परिभाषाणाञ्च अनियमे नियमार्थमेव प्रवृत्तेः। कश्चन कथयेत्, भोः किमर्थम् अत्रापि भवेत्, षष्ठी श्रूयमाणा अस्ति खलु, अवयवावयवित्वसम्बन्धः उत्पन्नश्चेदपि परिभाषा तु अस्ति एव खलु। तस्याः परिभाषायाः अवयवावयविभावसम्बन्धे सत्यपि कुतः प्रवृत्तिः न भवति इति चेत् एकं कारणं तु तत्र उक्तमेव, नाम अत्र अनिर्धारितसम्बन्धविशेषत्वं न गम्यमानं वर्तते अस्याः षष्ठ्याः, अतः न उपतिष्ठते। अपरमपि तत्र दृढं कार्यं कारणं किं, परिभाषाणाम् अनियमे नियमार्थमेव प्रवृत्तेः। अस्माभिः पूर्वं पठितम् अनियमे नियमकारिणी परिभाषा इति। अतः यत्र अनियमः जायमानः अस्ति, कीदृशः अनियमः नाम एषा षष्ठी अस्ति भोः, इकः यण अचि अथवा ऊदुपधायाः इत्यत्र
उपधायाः इति च षष्ठी। अत्र नियमः अनियमः जायमानः वर्तते, नाम अस्याः षष्ठ्याः कश्चन अर्थः न ज्ञायमानः वर्तते। अतः तादृशे अनियमे प्रसक्ते एव नियमार्थं परिभाषा भवति। यत्र तु आदौ एव नियमः वर्तते, आदौ एव स्पष्टता वर्तते, तत्र किमर्थं परिभाषा? तत्र तु परिभाषायाः आवश्यकता एव नास्ति। एवं खलु? तदेतदाह। अतः तत्र इदमुच्यते, किमुच्यते, अनिर्धारितेत्यादिना इति। नाम एतावन्तम् आशयं मनसीकृत्य तत्र सूत्रार्थम् उक्तवान्। किम्? अनिर्धारितसम्बन्धविशेषा षष्ठी स्थाने योगा बोध्या। अतः ऊदुबधाया गोः इत्यत्र गोः इत्यस्य तु सम्बन्धः निर्धारितः, अवयावयविभावसम्बन्धः वर्तते। अतः तत्र तु षष्ठ्यर्थः अवगम्यन्ते, सम्बन्धः इति। परन्तु उपधायाः इत्यस्य नावगम्यते। कथं? साक्षात् तथैव यथा इको यणचि इत्यत्र इकः इत्यस्य तत्र सम्बन्धविशेषः अथवा षष्ठ्याः अर्थविशेषः नावगम्यते इति तथा। समीचीनम्। इदानीम् अनिर्धारितसम्बन्धविशेषा इति यत् सूत्रार्थे उक्तं तस्य अग्रे विग्रहं कथयन् अस्ति। किं कथयति पश्यन्तु। अनिर्धारितः सम्बन्धविशेषः यस्याः इति विग्रहः। स च विग्रहः अस्माभिः पूर्वमपि उक्तः आसीत्, यदा सामान्येन सूत्रार्थः दृष्टः आसीत्। एतावता कृतेन विवरणेन अपि अयं विग्रहः भवतां स्पष्टः जातः स्यात् इति अहं तत्र भावयित्वा अग्रे गच्छामि। कथयति अग्रे। तदेवम् उदाहृतप्रकृतभाष्यरीत्या इको यणचि इत्यादौ षष्ठी स्थानरूपसम्बन्धविशेषार्थिका इति स्थितम्। अवगम्यते वा न वा? इको यणचि इत्यादिषु इति सूत्रे तत्र इकः इति या श्रूयते, नाम एतावत्पर्यन्तं भाष्ये यथा यथा उदाहृतं तद्वत् तद् भाष्ये उदाहृतप्रसङ्गानुसारेण अथवा भाष्ये यथा विवरणं प्रदत्तं वर्तते अस्य तद्रीत्या, नाम तद्भाष्यं पुरस्कृत्य तदेवम् उदाहृतप्रकृतभाष्यरीत्या। प्रकृतभाष्यरीत्या नाम प्रकृते यत् सूत्रं प्रचलति। किं सूत्रं प्रचलति? षष्ठीस्थाने योगा इति सूत्रं यद् प्रकृते अस्माभिः पठ्यमानं वर्तते, तत्सूत्रे भाष्ये तत्र यथा प्रकारः उक्तः अथवा यथा व्याख्यानम् अस्य सूत्रस्य कृतं तद्रीत्या इको यणचि इत्यादौ षष्ठी, नाम इको यणचि इत्यादौ या षष्ठी विभक्तिः वर्तते सा षष्ठी स्थानरूपसम्बन्धविशेषार्थिका इति स्थितम्। तच्च अस्माभिः दृष्टमेव। सम्बन्धविशेषार्थिका नाम स्थाने योगा षष्ठी इत्यर्थः। अग्रे कथयति। मतुप्सूत्रे भाष्ये तु मतुप्सूत्रभाष्ये तु मतुप्सूत्रभाष्यं किं नाम मतुप्सूत्रं किं नाम मतुप्प्रत्ययविधायकं सूत्रम् अथवा मतुप्विधायकसूत्रं मतुप्सूत्रम् उत्तरपदलोपः, विधायक इत्यस्य लोपः। अस्तु, तच्च सूत्रं किं भवति इति चेत् तदस्यास्त्यस्मिन् इति मतुपु इति भवति। तत्र कथयति मतुप्सूत्रभाष्ये तु अनन्तरादयः न षष्ठ्यर्थाः इति स्थितम्। उपरि अस्माभिः उक्तं खलु आनन्तर्यं सामीप्यं प्रसङ्गश्च। तत्रापि अन्यतमार्थनिर्धारणार्थमिदं सूत्रम् इति उक्तं, नाम अन्यतमार्थः तत्र भवति प्रसङ्गः, स्थानञ्च प्रसङ्गः इति अग्रे वक्ष्यते खलु। तर्हि किमुक्तम्? अनन्तरादयः षष्ठ्याः अर्थाः न भवन्ति इत्युक्तं। तत्र अनन्तरम् आनन्तर्यं नाम तदेव अव्यवहितत्वम् इति यदा शब्देषु परस्परं भवति तादृशः अर्थः अत्र न स्वीक्रियते इति सः सिद्धान्तः तत्र सिद्धान्तितः अथवा सः विचारः तत्र सिद्धान्तितः अथवा तथा तत्र उक्तम् इति। अग्रे कथयति। एवं सति स्थाने इति सप्तम्यन्तपदेन
योगः यस्याः इति विग्रहे स्थाने इति सप्तम्यन्तस्य अनुकरणम् इति। नाम यः अस्माभिः विग्रहः कृतः उपरि, कः स्थाने योगः यस्याः, सा स्थाने योगा षष्ठी, बहुव्रीहिः खलु आश्रितः, तद्विषये अत्र कथ्यमानम् अस्ति। नाम स्थाने इति सप्तम्यन्तेन, नाम स्थाने इति यत् सप्तम्यन्तं वर्तते तस्य तत्सप्तम्यन्तपदेन योगः यस्याः, नाम यस्याः षष्ठ्याः योगः तादृशस्थाने इति सप्तम्यन्तेन पदेन सह भवति इति विग्रहे स्थाने इति सप्तम्यन्तस्य अनुकरणं कृतं वर्तते इति विग्रहवेलायां। यस्य च विषये अस्माभिः अलुक् इति कथितम्। अग्रे कथयति, षष्ठीश्रुतौ स्थाने इति सप्तम्यन्तं पदमुपतिष्ठते इति फलति। यथा इको गुणवृद्धिः इत्यत्र चर्चितम्, अचश्च इत्यत्र चर्चितं, किं गुणः भवतु, वृद्धिः भवतु, अथवा ह्रस्वः भवतु, दीर्घः भवतु, प्लुतः भवतु, तत्र क्रमशः एते आगत्य स्वयमेव तिष्ठन्ति। के इकः, गुणः भवतु, वृद्धिः भवतु, तत्र तु इकः इति षष्ठ्यन्तम् उपतिष्ठते। स्वयमेव आटोमेटिकली एव आगत्य तत्र तस्य उपस्थितिः भवति। अतः सः तत्पदं तत्र आगत्य अर्थं ग्राहयति, इकः स्थाने भवतु इति। एवम् अचः, ह्रस्वदीर्घप्लुतकार्याणि यत्र विधीयन्ते तत्र अचः इति आगत्य उपतिष्ठते। अतः सः तत्र अर्थं कथयति, अचः स्थाने भवतु। एवमेव यत्र इकः, अचः इत्यादि षष्ठीश्रवणं यत्र यत्र जायते शास्त्रे, षष्ठीश्रुतौ स्थाने इति सप्तम्यन्तं पदम् उपतिष्ठते। नाम स्थाने इति पदं स्वयमेव तत्र आगत्य उपस्थितं भवति इति भवन्तः इति अस्माभिः अवगन्तव्यम् इति फलति। नाम इति एतादृशः अर्थः तत्र आहत्य षष्ठीस्थाने योगा इत्यस्य सूत्रस्य फलति इत्यर्थः। समीचीनं। तर्हि नाम परन्तु तत्र अवधानं तु तदेव कर्तव्यं, निर्धारितसम्बन्धगम्यमानत्वं स्यात् तस्याः षष्ठ्याः। उदूपतः गोः इत्यत्र अवयवावयविभावसम्बन्धः गोः इति षष्ठ्या बोधितः एव खलु। अतः तत्र षष्ठीस्थाने योगा इत्यस्य प्रवृत्तिः न भवति। तत्तु अवश्यं स्मर्तव्यं। तच्च प्रसङ्गानुरोधेन तत्र तत्र इतोपि विषयः स्पष्टतां यास्यति। अस्माकञ्च अग्रे पठिष्यमाणेन शास्त्रेण सः विषयः अनुभवगोचरः जायमानः भविष्यति। अग्रे किं कथयति तत् पश्यन्तु। स्थानेन, स्थानपदार्थेन, स्थानेन अर्थात् स्थानपदार्थेन योगः यस्याः इति तृतीयान्तविग्रहे तु, अर्थात् एवं रीत्या इति विग्रहः कर्तव्यः। कथं विग्रहः? स्थानेन योगः यस्याः। यदि तथा विग्रहः कर्तव्यः तर्हि स्थाने योगा इति तत्र कथं स्थाने इति श्रूयेत? तर्हि तत्र उच्यते स्थानेन, अर्थात् स्थानेन इत्यस्य कः अर्थः? स्थानपदार्थेन, नाम स्थानम् इत्यनेन इति तस्य सप्तम्यन्तं यदुच्यते तत्पदार्थयोगेन योगः यस्याः इति तृतीयान्तविग्रहे तु, नाम एवं रीत्या तृतीयान्ततया यदि विग्रहः प्रदर्श्यते तर्हि तु कथयति, अध्याहृतस्थानपदार्थनिरूपितसम्बन्धार्थिका इत्यर्थः। समीचीनम्। एवं खलु? तर्हि अध्याहृतस्थानपदार्थनिरूपितसम्बन्धार्थिका इत्यर्थः गमिष्यति। इत्यर्थः तर्हि तत्र अवगन्तव्यः कस्य? सूत्रस्य। नाम तत्र तत्र अस्माभिः स्थानपदार्थः यः वर्तते सः अपि कीदृशः? अध्याहृतः। नाम सर्वत्रापि स्थानपदार्थस्य अध्याहारः कर्तव्यः। क्व? यत्र यत्र षष्ठी श्रूयते। अतः तादृशस्थानपदार्थनिरूपितसम्बन्धा या षष्ठी, सम्बन्धार्थिका एषा षष्ठी भवति इति अर्थः तत्र अस्माभिः अवगन्तव्यः। यदि स्थानेन पदार्थः, स्थानेन योगः यस्याः सा स्थाने योगा, एवं रीत्या यदि विग्रहः कर्तव्यः। परन्तु तत्र एकारः कुतः आगच्छति? तत्रापि विचारः अस्ति। सः विचारः अन्यत्र चर्चितः, एतेन न चर्चितः। तत्तु
तत्त्वबोधिन्यां पश्यन्तु, अधः तत्त्वबोधिन्यां विचार्यते। स्थानेन योगः यस्याः इति विग्रहः अधः पश्यन्तः सन्ति किल। निपातनात् एत्वं, यदि एवं तृतीयान्ततया भवद्भिः तत्र विग्रहः कर्तव्यः तर्हि तत्र निपातनादेव अस्माभिः एत्वं ज्ञातव्यं। तत् स्थाने योगा इत्यत्र निपातनवशादेव एकारः तत्र ज्ञातव्यः। आम्, यत्र तु वयं स्थाने योगा नाम तत्र पूर्वमपि एतादृशः एव विग्रहः कृतः खलु। स्थानेन योगः यस्याः इत्येव खलु विग्रहः कृतः अस्ति। तर्हि अत्र कथं विग्रहः क्रियमाणः वर्तते? पूर्वं कः विग्रहः उक्तः अत्र? स्थाने इति सप्तम्यन्तपदेन योगः यस्याः इति विग्रहे स्थाने इति सप्तम्यन्तस्य अनुकरणम्। अस्तु, एकः विषयः। सा तु पङ्क्तिः अस्माभिः अवगता। तृतीयान्ततयापि विग्रहः भवितुमर्हति। यः च विग्रहः आरम्भे दर्शितः, पश्यन्तु, स्थानेन योगः यस्याः इति विग्रहः, तत्र तु तृतीयान्ततया एव विग्रहः दर्शितः। तत्र अत एव तत्र उक्तं खलु निपातनात् एत्वं, नाम निपातनात् एव अत्र एत्वं वक्तव्यं। यदि तृतीयान्ततया विग्रहः कर्तव्यः, सप्तम्यन्ततया विग्रहः यदि कर्तव्यः तर्हि तु सप्तम्यन्तस्य अनुकरणम् अत्र विग्रहे वर्तते इति कश्चन विचारः अत्र उपस्थापितः। नाम उभयविधः विग्रहः अत्र कर्तव्यः भवितुम् अर्हति। तृतीयान्ततयापि विग्रहः भवितुम् अर्हति, सप्तम्यन्ततयापि विग्रहः भवितुम् अर्हति इति कश्चन विचारः अत्र। तत्र तृतीयान्ततया यदि विग्रहः कर्तव्यः तर्हि एकार नाम स्थाने योगा इत्यत्र स्थानशब्दस्य एदन्तत्वं तत्र निपातनीयं। तस्य निपातनेन एव तस्य एदन्तत्वम् अस्माभिः ज्ञातव्यं। निपातनं नाम सूत्रे पाठसामर्थ्यात् तस्य एकारत्वम् अस्माभिः ज्ञातव्यं। यदि तु सप्तम्यन्ततया अस्ति तर्हि तु निपातनस्य अपेक्षा नास्ति। स्थाने इति यद् वर्तते तस्य स्थाने इत्यस्य तत्र अनुकरणमात्रेण एव सिद्धिः कर्तव्या इति। नाम सप्तम्यन्तस्य अनुकरणं विधाय एव तत्र सिद्धिः कर्तव्या इत्यर्थः। इति उभयविधविग्रहविचारः अत्र अस्ति कृतः। तावदेव। अग्रे कश्चन विचारः उच्यते। किमुच्यते? कथयति, अस्तेर्भूर्भवतीति सन्देहः स्थाने अनन्तरे समीपे इति इत्यादि प्रकृतसूत्रभाष्यस्य तु अस्तेः अनन्तरे इति अध्याहृत अनन्तरादिपदार्थनिरूपितसम्बन्धी षष्ठी इत्येवार्थः। तत्र नाम अस्मिन्नेव सूत्रे भाष्ये, कस्मिन् सूत्रे भाष्ये? षष्ठीस्थाने योगा इति सूत्रे भाष्ये एव। तत्र भाष्ये कः प्रसङ्गः अस्ति तदहं भवतां पुरतः अत्र उपस्थापयितुम् इच्छामि। भाष्ये एवम् अस्ति, पश्यन्तु, एका पङ्क्तिः अस्ति। यदि भवन्तः अपि भाष्यम् उद्घाट्य पश्यन्ति तत्र स्पष्टीभवति विषयः। तत्र उच्यते भाष्यकारेण अस्तेर्भूर्भवतीति सन्देहः। अर्थात् अस् धातुः यः वर्तते तस्य भू इति भवति इति एकं सूत्रमेव वर्तते, अस्तेर्भूः इति। नाम अस् धातोः केषुचित् लकारेषु परतः भू इति आदेशः भवति। यथा अस् धातोः लिट् लकारे बभूव इत्येव प्रयोगः भवति। लृट् लकारे अपि भविष्यति इत्येव भवति, असिष्यति इति न भवति। अस्तु, तर्हि अस्तेर्भूः नाम अस् इत्यस्य स्थाने भू भवति इत्येव खलु अर्थः ज्ञायते। तर्हि किं कथयति? कथयति अस्तेर्भूः, अत्र भाष्यकारः कथयति अस्तेर्भूर्भवतीति सन्देहः। नाम अस्तेः भू भवति इत्यत्र सन्देहः। कः सन्देहः? अग्रे कथयति स्थाने अन्तरे समीपे इति। नाम अत्र अस् इत्यस्य स्थाने षष्ठी भवति वा, अथवा अस् इत्यस्य अनन्तरे नाम अव्यवहितत्वे सति षष्ठी भवति वा, अथवा समीपे नाम अस् इत्यस्य समीपे तत्र भू इति भवति वा इति।
नाम अस् इत्यस्य स्थाने भू इति आदेशः वा अथवा अस् इत्यस्य अव्यवहितत्वे सति भू इति भवति वा अथवा अस् इत्यस्य समीपे आगत्य तत्र भू भवति वा इति। तर्हि तत्र भाष्यकारः कथयति अग्रे व्याख्यानतो विशेषप्रतिपत्तिर्न हि सन्देहादलक्षणम् इति स्थाने इति व्याख्यास्यामः। नाम स्थाने भवति इत्येव तत्र वयं व्याख्यानं करिष्यामः इति तत्र उच्यते। परन्तु अत्र इदानीम् एतं व्याख्यातारं पश्यामः। सः किं कथयन्नस्ति इति चेत् तस्य पङ्क्तिं पश्यन्तु इदानीं किं कथयति सः। अस्तेर्भूर्भवति इति सन्देहः स्थाने अनन्तरे समीपे इति भाष्यस्य पङ्क्तिं तु दत्तवान्। अग्रे किं कथयन्नस्ति तत् पर्यालोचयामः। कथयति इति इत्यादि प्रकृतसूत्रभाष्यस्य तु नाम एवं रीत्या भाष्ये या पङ्क्तिः दृश्यते तत्र तस्य भाष्यस्य तु अस्तेः अनन्तरे अनन्तरं नाम तत्र अव्यवहितत्वम् इति खलु उच्यते। अस्तेः अनन्तरे इति अध्याहृत् अनन्तरादिपदार्थनिरूपितसम्बन्धी षष्ठी इत्येव अर्थः। नाम अनन्तरादिपदार्थनिरूपितसम्बन्धी षष्ठी अस्ति सा। निरूपितसम्बन्धी इति कथं प्रयोगः कृतः इति तु द्रष्टव्यं। निरूपितसम्बन्धिनी इति खलु वक्तव्यं या भवति षष्ठी इति। अथवा निरूपितसम्बन्ध इत्यस्मात् स्त्रीप्रत्ययं कुर्वन्नस्ति वा इति अस्य प्रयोगस्य साधुत्वं किञ्चित् चिन्तनीयम्। वस्तुतः तत्र तु भाष्यकारेण एवमेव उक्तम् अग्रे किं स्थाने इति व्याख्यास्यामः एतदेव। अतः तत्र कथम् अत्र अनन्तरादिपदार्थनिरूपितसम्बन्धी एषा षष्ठी वर्तते। यदि अनन्तरादिपदार्थनिरूपितसम्बन्धिनी एषा षष्ठी स्वीक्रियेत क्व अस्तेः भू तर्हि तु तत्र अस् धातोः अव्यवहितत्वे तत्र भू इत्यस्य प्रवृत्तिः स्यात्, न तु अस् इत्यस्य स्थाने भू इत्यस्य प्रवृत्तिः स्यात्। अतः बालमनोरमाकारस्य एषा या पङ्क्तिः अत्र उक्ता वर्तते तस्यां पङ्क्तौ भवति कश्चन मम सन्देहः। परन्तु एतेन किं विवक्षितम् इति नाम अनन्तरादिपदार्थनिरूपितसम्बन्धिनी षष्ठी तु अत्र न सूत्रां स्वीकर्तुं शक्यते इति तु विषयः स्पष्टः एव। कुतः यतः तत्र अव्यवहितत्वे नाम यः अस् धातुः वर्तते तस्य अव्यवहितत्वे क्वचित् भू इति स्यात्, न तु अस् धातोः स्थाने स्यात्। अतः अत्र यावद् नाम तत्र अनन्तरादिपदार्थ इत्यस्य स्थाने वस्तुतः यावदहं चिन्तयामि अध्याहृतस्थानपदार्थनिरूपितम् स्थानपदार्थनिरूपितसम्बन्धिनी एषा षष्ठी इति वक्तव्यम् आसीत् एतेन। एवं खलु? अथवा अधिकं स्वारस्यं किम् अत्र विवक्षितं स्यात् तदर्थं शब्देन्दुशेखरः इति ग्रन्थः द्रष्टव्यः एकवारं। यदि तत्रापि एषः विचारः एवं न लभ्यते तर्हि तु किञ्चिदत्र चिन्तनीयम्, एषा पङ्क्तिः चिन्तनीया। कुतः? यतः भाष्यकारः तत्र साक्षात् वदन्नस्ति, नाम तदेव अस्तेर्भूः भवतीति इत्यत्र सन्देहः भवति। कः सन्देहः? नाम स्थाने अन्तरे समीपे इति तत्र कथयति सन्देहमात्रमेतद् भवति। सर्वसन्देहेषु चेत् इदमुपतिष्ठते, नाम सन्देहेषु सत्सु तत्र एका परिभाषा उपतिष्ठते। का? व्याख्यानतो विशेषप्रतिपत्तिर्न हि सन्देहादलक्षणम्। तर्हि तत्र अग्रे स्पष्टतया कथयन्नस्ति व्याख्याता किं भाष्यकारः किं स्थान इति व्याख्यास्यामः। नाम स्थान इत्येव तत्र व्याख्यानं वयं करिष्यामः। नाम अस्तेः स्थाने नाम अस् इति धातोः स्थाने इत्येव तत्र व्याख्या कर्तव्या। अग्रे च किम् उक्तवान् भाष्यकारः? न तर्हि इदानीम् अयं योगः कर्तव्यः वक्तव्यश्च किं प्रयोजनं
षष्ठ्यन्तं स्थानेन यथा युज्येत यतः षष्ठ्युच्चारिता किं कृतं भवति निर्दिश्यमानस्यादेशाः भवन्ति इत्येषा परिभाषा न कर्तव्या भवति। अस्तु, तत्र अग्रे अन्ये विचाराः सन्ति, परन्तु अस्तेर्भूः इत्यादिषु तत्र अध्याहृत अनन्तरादिपदार्थनिरूपितसम्बन्धिनी षष्ठी इति तु कथं वक्तुं शक्यते भोः? स्थानषष्ठी एव सा तत्र साक्षात् उच्यमानं वर्तते। स्थाने इति व्याख्यास्यामः, नाम स्थाने इत्येवं रीत्या तत्र व्याख्यानं करिष्यामः इति तत्र स्फुटतया एव उक्तं वर्तते। अतः कथमिदम् उच्यमानं वर्तते तत्र व्याख्यात्रा इति एतदर्थम् एकवारं शेखरग्रन्थः यदि अवलोक्येत तर्हि निश्चयेन तत्र यदि एषा पङ्क्तिः अस्ति तर्हि तु चिन्तनीयं, तत्र यदि नास्ति तर्हि तु अत्र टीकायाः एषा पङ्क्तिः चिन्तनीया। शेखरं च यदि पश्यामः तर्हि शेखरे एवम् उक्तम् अस्ति, पश्यन्तु तत्र अस्तेरनन्तरे इत्यादेः अपि अनन्तरादिनिरूपितसम्बन्धे इत्येव अर्थः। षष्ठीमात्रोच्चारणे स्थानपदाध्याहारः इति अन्यत्र विस्तरः इति, नाम अन्यत्र तत्र प्रतिपादनम् अस्ति। यद्यपि सम्यगेव लिखितवान् अस्ति व्याख्याता अत्र, परन्तु अत्र कश्चन अस्ति प्रौढः विचारः। भाष्यस्य एव बहुविधान् सिद्धान्तान् आदाय तत्र आदौ तत्र नाम अध्याहृत अनन्तरादिपदार्थनिरूपितसम्बन्धिनी षष्ठी अस्तेर्भूः इत्यादौ प्रतिपाद्यते। ततः परं तत्र अर्थः तु अयमेव आयाति, परन्तु कयाचित् युक्त्या आयाति। सा च युक्तिः प्रौढग्रन्थेषु भवति चर्चिता इति कृत्वा, परन्तु यदि पङ्क्तिं शेखरस्य पङ्क्तिम् अत्र यच्छन् अस्ति टीकाकारः तर्हि तत्र समग्रं विवेचनं विवरणं सरलीकृत्य वक्तव्यं। यतः अस्याः पङ्क्तेः कथनसमये अपि शेखरकारः अपि कथयन् अस्ति, नाम इति अन्यत्र विस्तरः, नाम एषः विषयः विस्तरेण क्वचित् अन्यत्र उक्तः अस्ति इति भवतु। तर्हि अस्याः पङ्क्तेः स्वारस्यस्य अवगमनाय कस्य अस्तेर्भूः इत्यादि अस्तेरनन्तरे इत्यादि पङ्क्तेः स्वारस्य अवगमनाय तु तत्र अन्ये भाष्यादिग्रन्थाः अथवा बृहच्छब्देन्दुशेखरग्रन्थः, लघुशब्देन्दुशेखरग्रन्थः, तत्र प्रौढः एषः विषयः भवति, तत्र गत्वा एव स्पष्टीकर्तव्यः भवति। भवतु नाम इदानीम् अग्रिमायां पङ्क्तौ पुनः प्रौढग्रन्थस्थमेव विषयं कथयन् अस्ति। किं कथयति इति चेत् अनन्तरादीनां षष्ठ्यर्थं तु नास्ति एव इति प्रौढमनोरमायां हलन्त्यम् इति सूत्रे स्थितं। नाम अनन्तरादयः ये अत्र अर्थाः उच्यमानाः वर्तन्ते, अनन्तरं, समीपम्, अपि च तत्र अन्यः कः अर्थः, एतेव आनन्तर्यं, सामीप्यम् इत्यादयः ये सन्ति तेषां तु षष्ठ्यर्थत्वम् एव न भवति इति प्रौढमनोरमाग्रन्थे हलन्त्यमिति सूत्रे तत्र विस्तरेण तत्रापि उक्तं वर्तते इति। अतः तत्रापि द्रष्टुं शक्यते। अग्रे किं कथयति, तद्व्याख्याने च शब्दरत्ने शब्देन्दुशेखरे च बहुधा प्रपञ्चितं। नाम प्रौढमनोरमायाः हलन्त्यम् इति सूत्रस्य व्याख्याने अपि तस्य व्याख्यानं भवति शब्दरत्नम् इति। अपि च अन्यच्च व्याख्यानं भवति प्रौढमनोरमायाः शब्देन्दुशेखरः। प्रौढमनोरमा इति कस्य व्याख्या भवति? सिद्धान्तकौमुद्याः व्याख्या भवति। तत्र च बहुधा प्रपञ्चितं, नाम तत्र बहुप्रकारेण तत्र व्याख्यातं वर्तते। अतः तत्रैव विस्तरेण अस्माभिः द्रष्टव्यम्। अस्तु, एवं तर्हि एतावता विवरणेन अस्माभिः किं ज्ञातम्? इदमेव ज्ञातं यत् अत्र या षष्ठीविभक्तिः वर्तते सा षष्ठीविभक्तिः स्थाने योगा वर्तते। तत्र अर्थनिर्धारणाय केचन उद्ग्रन्थस्थाः अपि विचाराः व्याख्यात्रा स्पृष्टाः, तावदेव। विशेषेण तु प्रौढग्रन्थाः द्रष्टव्याः। भवतु, इदानीम् अग्रे अत्र कश्चन विचारः क्रियमाणः अस्ति। कः विचारः अस्ति? अनिर्धारितेति किम् इति एतं विचारं वयं
अग्रिमे पाठे पठिष्यामः। अद्य तावत् अस्य पाठस्य अत्रैव उपसंहरणं कुर्मः। एवञ्च संज्ञाप्रकरणस्यास्य एषः सप्तमः पाठः अपि समाप्तिं गतः। अग्रिमः पाठः अष्टमः पाठः। तस्मिन् पाठे एतत् सूत्रमादाय एव इतोपि विचारः कर्तव्यः वर्तते। षष्ठीस्थाने योगः इति। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।